श्री गणेशाय नमः। श्री महालक्ष्मी महा हरि ओम। हिरण्यवर्णां हरिणीं सुवर्णां रजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवह्ये श्रीर्मार्देवी जुषताम्। कांसोस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे सितां पद्मवर्णां तामिहोपवये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टां मुदारां तां पद्मिनीं शरणमहं प्रपद्ये। अलक्ष्मीं नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं दधातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाश्ययाम्यहम्। आभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं। मनसः काममाकुतिं वाचः सत्यमशीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपस्त्रजन्तु स्निग्धानि चिकलितवस मे गृहे निचदेवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आर्द्रां यष्करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम्। यशुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशरचञ्च श्रीकां सततं जपेत्। फलश्रुति पद्मानने पद्मवी पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्व। पद्मानने पद्म उरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यम्। अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामाश्च देहि मे। पुत्रपौत्रं धनं धान्यं हस्तश्वादी गवेरथं। प्रजानां भवसि माता आयुष्यमन्तुं करोतु मे। धनमग्निर्धनं वायु धनं सूर्यो धनं वसु धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्तु मे। वैनतेय सोमं पिबतु रुद्रः सोमं धनस्य सोमिनो मह्यं दधातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्। सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं। श्रीवर्चस्वम् आयुष्यम् आरोग्यम् अविधातशोभमानं मह्यते। धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम्। आनन्दकर्दमश्रीदचिक्लीतिथि विश्रुतः ऋषेश्च श्रिया पुत्रा मयि श्रीर्देवी देवतः। लक्ष्मी माता की जय।